ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षे प्रोतिप्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमरारीति सदसि प्रतिज्ञामातेने तव किल वताढौ मधुरिपो। विधातारं स खलु तपसि त्वा न चिरतः पुरुः साक्षात् कुर्वन् सुरनरमृगाद्यैर्य निधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्रातहरतदिवन् त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधिः हृदये सूक्ष्मवपुषा न तन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् धिया यातं मत्वा स खलु जितकाशीनिववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेरधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्या त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन् तव चरणदास्यन्निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिषक्ष चिरममुं गुरुप्रोक्तञ्चासाविदमिदमभद्राय दृढमेत्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टे तनये भवद्भक्तिं वर्यामभिगदिदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्य भिविदन् वधूपायानस्मिन् यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैदष्ट्योऽप्यनशनगराहार विद्भुतः गिरीन्द्रावक्षिप्योऽप्यहः परमात्मन्नयि विभो त्वयि त्वयि न्यस्त्यात्मत्वात् किमपि न निपीडामभजता ततः शङ्काविष्टः स पुनरिति दुष्टोऽस्य जनकः गुरुक्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरुश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परमपि विज्ञानमशिषेत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं ऋषुन्धप्रायैनं कुलहतक कस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमतिधीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म
प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनं स्तम्भे भट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आघूर्णजगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वा यन् किल दैत्यराजहृदये पूर्वं कथाप्यश्रुतं खम्भः कश्चन सम्पपातचलितोऽप्यम्भोज भूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणि स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो किं भीषणमेतदद्भुतमिति विरुद्धाम् उद्भ्रान्तचित्ते सुरे विस्फुर्जद्धवल रोम विकसद्वर्ष्मा समाजृम्भद्राः तप्तस्वर्णसवर्णघूर्णदधिरूक्षाक्षं सटाकेसर प्रोत्रं पप्रनिकुम्बिताम्बरमहो जीयात्तवेदौ वपुः व्याप्तव्याप्तमहादरी सखमुखं खड्गो ग्रवल्गन्महाजिह्वा निर्गमदृश्यमान सुमहादंश्रायुगोड्डामरम् उत्सर्पद्वलिभङ्गभीषणहनुं हस्त्वस्तवीयस्तरग्रीवं पीवरदोषतोद्गतजनक्रूरांशुदूरोल्बणम् व्योमोल्लङ्घिघनाघनोपमघन प्रध्वान निर्धावितस्पर्धालु प्रकरन्नमामि भवतः सन्नारसिंहौ वपुः नूनौ विष्णुरयन्निहन्यमुमिति भ्राम्यद्गधा भीषणम् दैत्येन्द्रं समुपाद्रवन्तमृदुधा दोभ्यां पृथुभ्याममुम् वीरो निर्गलितोऽध खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासो द्यतन्त्वामहो भ्राम्यन्तन्दितिजाध्वमं पुनरपि प्रोद्गृह्य दोर्भ्याञ्जवात् द्वारे भूर्युगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नधिगर्भ निर्भरगलत्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मध्वर्ष्मणि मृत्युत्पत्त्य समस्तदैत्यपटलीं चाख्याध्यमाने त्वयि भ्राम्यत् भूमिविकम्पितां बुद्धिकुलं व्यालोलशैलोत्करं प्रोत्सर्पच्छरं चरामहो दुःस्थामवस्थां दधौ तावन्मांसवपका
तावन् मांसवपाकरालवपुषङ्कुरान्त्रमालाधरम् त्वां मध्ये सबमिद्धरूकोपमुषितन् दुर्वार गुर्वारवम् अभ्येतुन्न शशाक कोऽपि भुवनै दूरे स्थिता भीरवः सर्वे शर्ववीर्यञ्च वासवमुखाः प्रत्येकमस्तोषता भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्मज्ञया बालके प्रह्लादे पदयो नमत्यपभ्ये कारुण्यभाराकुलः शान्तस्त्वङ्करमस्य मूर्ध्नि समधास् स्तोत्रैरधोद्गायतः तस्या कामधियोऽपि ते निभवरल्लोकाय चानुग्रहम् एवन्नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिधश्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते तत्ताधिङ् निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् इति श्रीमन्नारायणीये नरसिंहावतारवर्णनम् नामा पञ्चविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।